महादेवी का वो कौन सा मंत्र है जिसमें सरस्वती जी का जन्म कथा छुपी हुई है? क्या आप लोग जानते हैं महादेवी के गुप्त मंत्र में सरस्वती जी का सृष्टि और रचना भी छुपा हुआ है? महादेवी का वो कौन सा मंत्र है जो कहता है कि सभी देवियों का सृष्टि माँ योग माया से ही हुआ है? ॐ अस्य श्रीकीलकमन्त्रस्य शिव ऋषि अनुष्टुप छन्द श्री महासरस्वती देवता श्री जगदपित्यर्थ सप्तति पाठाङ्ग त्वेन जप विनियोग। ॐ नमश्चण्डिका मार्कण्डे वाच। अं विशुद्ध ज्ञानदयाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्ति निमित्ताय नमः समार्थधारिणे। सर्वैतदिजान्य मन्त्राणामपि सोऽपि वाप्नोति सतं जगदत्र सिद्धं तटनिनि वस्तुनि सकलान्यपि एतेनस्तु पदां देवी स्तोत्रमात्रेण सिद्धति। न मन्त्र न औषधं तत्र न किञ्चिदपि विद्यते। विना जाप्येन सिद्ध्येत् सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकसङ्कामिमाङ्गरौ कृत्वा निमन्त्रयामास सर्वमेवमिदं स्वं तत्र न च गुप्तं चकारस समाप्तिर्न च पुण्यस तान्यतारिचन्द्रां सोऽपि क्षममाप्नोति सर्वमेवं न संशयो। कृष्णायां वा चतुर्दश्यामष्टं अष्टम्यां वा समाहितो चोदाति प्रतिगृह्णाति नन्नते च प्रसीदति। इत्थं रूपेण क्लेन महादेवेन क्रीतं यनिष्कीलं विधायिनं नित्यं जपति सम्पूर्णं ससिद्ध स गणसोऽपि गन्धर्व जायते नर न चैवापीडतस्य वयं कप्यो जायते नापमृत्युवशं याति मृतमक्षमाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत् न कुर्बाण विनश्यति ततगातैव सम्पन्नमिदं प्रारभते बुद्धै सभ्यगादि यत्किञ्चित् दुष्यते ललाजने तत्सर्व तत्प्रसादेन तेन जाप्यमिदं स्वं सन्नैस्तु जाप्यमानेऽस्मिन् सत्य सम्पत्तिरोचकै भवत्यव समुद्रापि तत प्रारभ्यमेव तत् असत्प्रसादेन सौभागारक सम्पदो तत्त्वानि परमक्ष त्वते सान किञ्चन्नै। ॐ।